सर्वार्धपर्यन्तवर्ती शिवपद प्राप्ति हेतुत्वात् तत्र व्याप्यम् अनुसृत्य व्याप्तस्य प्राप्तिः न संभाव्यते, किन्तु व्याप्तम् अनुसृत्य स तु यं यं तत्त्वं यद्यत् तत्त्वं व्याप्नोति तस्मिन् तस्यापि प्राप्तिर्भवति। अत एव सर्वार्धपर्यन्तवर्ती शिवप्राप्ति हेतुत्वात् विद्या प्रभृतिः त्यक्त्वा विद्यापर्यन्तं यदवा विद्याम् आरभ्य विद्या प्रभृति शक्तिपर्यन्तं तत् त्यक्त्वा शिवतत्त्वम् अभ्यस्य एतदैकनिष्ठः स्यात्, शिवतत्त्वैकनिष्ठः स्यात्। एयान् पदार्थान् संत्यज्य इति पाठे स्पष्ट एव। शिवगर्भे स्थितः प्राणायामादिकानपि जहाति जन्तुर्यः प्राणान् स शिवत्वं प्रतिपद्यते। यदि शिवतत्त्वे समाविष्टः तर्हि प्राणायामम् आरभ्य और धारणा, ध्यान, समाधि, ऊह, जप इत्यादीन् परित्यजन् अपि जन्तुः शिवत्वं प्रतिपद्यते। यद्वा जहाति जन्तुर्यः प्राणान् प्राणायामादिकान् अपि यः जन्तुः प्राणान् जहाति, अर्थात् तत्र जहाति अर्थात् प्राणास्त्यजति मृत्योः अनन्तरं स शिवतामेति अपवृज्यते इत्यर्थः। तत्र प्राणान् त्यजति इत्यस्य को अर्थः तत् सिद्धानां मरणं मृत्युः मोक्षश्च समकालिकं भवति इति तन्त्रागमेषु प्रसिद्धम्। आसां तावद्व्याप्ति विषया चिद्व्यक्तिर्वक्ष्यमाण उत्क्रान्तविधिं विनापि परमेश्वर ध्यान जपगर्भान् प्राणायामान् कुर्वन् यो जन्तुः प्राणान् त्यजति, अर्थात् उत्क्रांति विधिं विनापि परमेश्वर उत्क्रांति विधि अत्र वर्तते। प्रयाणकाले मनसा चलेन भ्रूर्मध्ये प्राणमाविश्य सम्यक्, अन्यत् किं वर्तते, भ्रूर्मध्ये प्राणमाविश्य सम्यक् ततं परं पुरुषमुपैति दिव्यम्। इदानीं श्लोकः न स्फुरति। प्रयाणकाले मनसा चलेन भक्त्या युक्तः भक्त्या युक्तः योग बलेन चैव योग बलेन भ्रुवोर्मध्ये प्राणमावेश सम्यक् सातं परं पुरुषमुपैति दिव्यम्। दिव्यम् अस्य नाम भवति उत्क्रांति विधि। तो वक्ष्यमाण अग्रे वक्ष्यति उत्क्रांति विधि, किन्तु साधारणतया उत्क्रांति विधि ईदृशी एव भवति। सर्वत्र एक सदृशी उत्क्रांति विधिर्भवति। परमेश्वर ध्यान जप गर्भान् प्राणायामान् कुर्वन् यो जन्तुः प्राणास्त्यजति स शिवतां वेति, अर्थात् अपवृज्यते। अत्र शिवगर्भान् समातिष्ठन् प्राणायामादिकान् अपि जहाति जन्तुः यः प्राणान् स शिवत्वं प्रतिपद्यते रूपं परं महेशस्य ध्यातुं शक्यं न जातश्चित्। अत्र मुनेः तत्र शंका भवति कि परमेश्वरस्य रूपादि परत्वात्, रूपतन्मात्राया विषयत्वात्, रूपस्य वन्येः गुणत्वात्, परमेश्वरस्य मनसमनुबुद्धिचित्तहङ्कारादीनां ध्यान सामग्र्या अपि तत्र मायाधस्तनीयेषु अन्तर्पतित्वात् परमेश्वरस्य रूपस्य ध्यानं कथं शक्यते। मुनिः भरद्वाजः पृच्छति, वैचित्र्यात् कल्पितं भ्रान्त्यै तत्रास्ता चेतसा कथम्। भ्रान्त्यैः वैचित्र्यात् यत् भ्रान्त्यैः वैचित्र्यात् तस्मिन् महेशस्य परमं रूपं जनाः ध्यातुं कथं शक्नुवन्ति इति पृच्छति। किल निष्कलस्वरूपस्य तद् भगवतः रूपं निराकारत्वे सति निरूपत्वात् ध्यातुं न शक्यम्। यदाहु आकारवास्त्वं नियमादुपास्यो नवस्त्वनुकारमुपैति बुद्धि तत्तद् घटादीन् ध्यायमाना बुद्धि घटाद्याकारा भवति। तो आकारवास्त्वं नियमादुपास्यो भवताम् आकारवतः एव भवता तत्र मन्ये उत्पलदेवाचार्यस्य काव्यवेत् नियमात् उपास्य नवस्त्वनाकारोपैति बुद्धिः,
अनाकारा बुद्धिं न उपै अथास्य परमार्थतो रूपा संभवेपि ध्यायिनां चित्तवृत्तिनिबन्धन भूताकार विशेष कल्पना तर्हि एतद् कल्पितं रूपं श्वेतपीतरक्तादिवैचित्र्यात् भ्रान्त्यै स्यात् तेन भूयैव विभ्रमः भविष्यति कथं तत्र चेतस आस्था स्थितिः कल्पत्वेन असत्यरूपविषये स्वभावचञ्चलस्य चेतसः कथं नियमनम् इति प्रश्नः अत्र समाधानम् तस्य पूर्वं किञ्चित् अच्छा इति जहाति इत्यस्य पुरा हेयान् पदार्थान् संत्यज्य इति पाठे स्पष्टार्थः सर्वान् पदार्थान् संत्यज्य शिवतत्त्वं समभ्यसेत् इति बाह्ये स्थिते सर्वम् आकलय्य स्वचक्षुषा सर्वान् पदार्थान् संत्यज्य शिवतत्त्वं समभ्यसेत् तदनन्तरं शिवगर्भान् समातिष्ठन् प्राणायामादिकानपि जहाति जन्तुर्यः प्राणान् अर्थात एतान् अपि इत्यस्य प्राणायामादीनाम् अपि यत्र शिवतत्त्व समातिष्ठन् यो जन्तुः प्राणास्य प्राणायामान् कुर्वन् परमेश्वर ध्यान जपगर्भान् प्राणायामान् कुर्वन् यो जन्तुः प्राणास्त्यजति स शिवताम् इति अपवृज्यते इत्यर्थः अत्र व्रज धातुः ज्ञानार्थं वर्तते अथात्र मुनिः प्रश्नयति शिवस्य शिवतत्त्वं तत्र प्राणायामादीनाम् अत्र अस्य अन्वयः अर्थान्तर ऊहे अस्य एवम् अर्थः अपि स्फुरति यः प्राणायामादिकान् अपि अनुतिष्ठन् शिवगर्भसमातिष्ठन् यः हेयान् पदार्थान् संत्यज्य प्राणायामादिकान् अपि यः जन्तुः जहाति जन्तु यः प्राणान् स शिवत्वं प्रपद्यते तत्र अग्रे मरणोत्क्रांत विधिमन्तरेण अपि यः केवलं परमेश्वर ध्यानज गर्भ प्राणायामादिकं यः करोति प्राणान् त्यजति स शिवतामिति अपवृज्यते इत्यर्थः किन्तु तत्र हेयं परित्यज्य हेयान् पदार्थान् परित्यज्य यः शिवे केवलं शिवतत्त्वस्य अभ्यासेन विषये एवं वर्तते तो प्राणायामादीनाम् अपि प्राणायामादि कुर्वतामपि प्राणायामादीन् कुर्वतः अपि शिवत्वव्याप्ति शिवत्वप्राप्तिर्भवति किन्तु मुनि कथयति तत्र ध्यानादीनां निरूपस्य रूपहीनस्य निष्कलरूपस्य भगवतः निराकारत्वे सति तद्ध्यातुं न शक्यते नवस्पनाकारमपैति बुद्धिः अनाकार वस्तुं बुद्धिः न उपैति अथास्य परमार्थतो रूपासंभवेति व्यायिनां चित्तवृत्तिनिबन्धन भूताकार विशेष कल्पना तर्हि एतत् कल्पितं रूपं रक्तपीत रक्तादिवैचित्र्यात् भ्रान्त्यै स्यात् कथं तत्र चेतस आस्था स्थितिः कल्पितत्वेन असत्यरूपविषये स्वभावचञ्चलस्य चेतसा कथं नियमनम् इति प्रश्नः अर्थात् समाधिः पार्थिव आप्ये विचित्रांगे न ध्येये धारणे तथाप्यभ्यासतः सिद्धा श्रूयन्ते योगिनः तयोः तो यदानीं पार्थिवे आप्ये विचित्रांगे विचित्रे पार्थिवे लांछनं तत्र कमल इत्यादि ध्येये धारणा इत्यनेन तथापि अभ्यासतः सिद्धाः श्रूयन्ते योगिनस्तयो एषु ध्येये न ध्येये धारणे तथा एषु धारणा ध्यानमपि न भवति धारणा अपि न शक्यते किन्तु अभ्यासतः एतेषां सिद्धिर्भवति तत्र अभ्यासतः सिद्धि अस्य भूतजयः और भूत शुद्धिः इत्यपि क्वचित् भूतशुद्धिः क्वचित् भूतजयः इति तन्त्रागमेषु अस्य वर्णनं वर्तते सत्यं रूपस्य भगवतः स्वरूपं मुक्तेन क्रमेण ध्यातुम् अशक्यम् तत्र तु निरावलम्बन उपदेशक्रमेण तत्स्वरूपावाप्तिर्भविष्यति यत्तु विचित्र्याद् वैचित्र्यात् कल्पितं भ्रान्त्यै इत्युक्तं न तावद्युक्तम्
वैचित्र्यात् कल्पितं भ्रान्त्यै तत्र वैचित्र्यात् नीलपीतादि वैचित्र्यं तत्र भ्रान्तिवशात् कल्पितं नास्ति, किन्तु आगमोक्त आगमरीत्या एतान् अनुसृत्य एतेषां तत्तत् लक्षणानि अनुसृत्य आगमोपदिष्टस्य ध्यानस्य परमार्थत्वेन अनुपपत्तिः तदुपतिष्ठत् तदुपतिष्ठत् तदुपदिष्ट तत्तद्विधिविधा विधि अनुष्ठानस्य कल्पिकत्वानु अभ्युपगमे सति दीक्षादेः अपि असत्यत्वात् अनर्थक्यम् इति कृतम् आगमेन। तो यदि वैचित्र्यात् कल्पितं भ्रान्त्यै तत्र वैचित्र्यात् कल्पितं तत्र केन कल्पितं यदि अवरेण केनचित् अनाप्तेन कल्पितं तत्र तर्हि वरं भ्रान्तिः स्यात्, किन्तु तद् उक्तं नास्ति। आगमोपदिष्टस्य ध्यानस्य परमार्थत्वेन कल्पिकत्वानुपपत्तेः। आगमे यत्तत्त्वस्य यद्रूपं चतुष्कोणं पृथिव्याः वर्तुलम् अपां त्रिकोणात्मकं तेजसः इत्यादिवत् आगमोपदिष्टध्यानस्य तत्र आप्त अर्थात् सर्वज्ञस्य परमेश्वरस्य एवं विधानात् तो इस परमेश्वरेण मम प्राप्तिः भक्तेभ्यः तत्र तत्तत् अधिकारानुरोधेन तत्तत् मार्गं अनुसर्तॄणां मम प्राप्तिः कथं स्यात् इति कृत्वा आगमशास्त्रं प्रणीतम्। तत्र काल्पिकत्वं न भवितव्यम्। तदुपदिष्ट विधि अनुष्ठानस्य काल्पिकत्वाभ्युपगमे सति दीक्षादेरप्यसत्यत्वात्। तो यदि आगमोक्त बहिर्व्यादीनाम् अवादीनां यत् तत्त्वं लक्षणम् इत्यादि भ्रान्त्यैः कल्पितमात्रं स्यात् तर्हि दीक्षादीनामपि असत्यत्वं प्रसज्येत। असत्यत्वात् अनर्थक्यं कृतम् आगमेन तर्हि सम्पूर्णम् आगमशास्त्रमेव निरस्तं स्यात्। किं च वैचित्र्यात् ध्येयं प्रति ध्यानम् अशक्यम् इति यदुच्यते तदास्तां तावत्। वैचित्र्यात् ध्येयं प्रति ध्यानम् अशक्यं तत्र यत् वैचित्र्यात् एव ध्यातुम् अशक्यत्वं भवति तत्तु न समीचीनं। परमेश्वराकृतिचिन्तनं चिन्तनं मय्यौ अपि एते सुस्पष्टपार्थिववारुण्याख्ये द्वे धारणे सकल सामान्य योगशास्त्र प्रसिद्धे। तो परमेश्वर आकृति चिंतन मय्यौ अपि तो परमेश्वरस्य आकृति मय्यौ तत्र परमेश्वरस्य आकृति भवति पीतवर्णम् और कठनं वज्रांचितं चतुष्कोणात्मकम् एते सुस्पष्ट पार्थिवाख्ये द्वे धारणे पार्थिव धारणा और वारुणी धारणा सकल सामान्य योग शास्त्र प्रसिद्ध शास्त्रे प्रसिद्धम विचित्र रूप वज्रांगितत्वात् सित सलिल उत्पला लांछितत्वात् न ध्येये न ध्येये न ध्येये न ध्येये ध्यातुं न शक्यते किन्तु शक्यत एव। मयैवं वक्तव्यम् एतु भ्रान्त्या वैचित्र्यात् ध्यानम् अशक्यम् इति न वक्तव्यम्, किन्तु ध्येये ध्यातुं न शक्य ध्यातुं तत्र उत्पललांछितत्वात् च न ध्येये ध्यातुं न शक्ये किन्तु शक्य एव। न चैव अत्राभ्युपगमो युक्तः यतस्तयोपाभिवाप्ययो धारणयोः तथा तथा रूपवैचित्र्ये सति साभ्यासानां योगिनाम् अनेकासिद्धयः श्रूयन्ते। पृथिवी तत्त्वस्य धारणया वज्र तत्र योगशास्त्रे प्रसिद्धं पृथ्वी तत्त्वस्य धारणया वज्रलाञ्छनादिकं भवति न वज्रप्रहारः भवति। यस्य पृथ्वी तत्त्वस्य यः योगी पृथ्वी तस्य धारणायां पृथ्वी तत्त्वे संयमेन योगिनः वज्रसंहनन नाम सिद्धिर्भवति। तद्वत् अप्सु अपां तत्त्वस्य धारणया योगी जलेन निमज्जति। यद्वा तेषां धारणया तत्तत् आप्यायनादि कर्म भवति तथा रूपवैचित्र्ये सत्यपि साभ्यासानां योगिनाम् अनेका सिद्धयः श्रूयन्ते। तथैव आगमोपदिष्टस्य धारणाफलस्य अनेकशः साभ्यासयोगिलब्धस्यापि या इयं प्रतीयेयं प्रतीतिः तस्यां सत्यामपि भोगविप्लुतचित्तस्य कथं स्यात् चित्तसंस्थितिः। अत्र चित्तसंस्थितिः संस्थितेरभावहेतुः
परमेश्वरस्य ध्येयाकारता नास्ति, निराकारत्वम् अत्र हेतुः नास्ति, किन्तु भोगविप्लुतचित्तस्य कृष्णनवनितादिषु यस्य चिदः रमते तस्य पृथिव्यादिषु तत्त्वेषु यदि पृथिव्यादीनामपि तत्र अन्तर्याम्यधिकरणे लिखितं यः पृथिव्यामन्तरे सञ्चरन् यः पृथिवीं वेद यं पृथिवी न वेद इत्यादि, तो ईक्षत्यादिकरणे अपि अपाम् और पृथिव्यादि रूपेण भगवान एव तावत् तत्र वर्तते। तो तत्र मनसः अनवस्थितिः भोगविप्लुतचित्तस्य न भवति। योगिनां तु अभ्यासवशात् भवत्येव। योगिनः तत्र तत्र धारणादिकं कुर्वाणाः अनुरूपां सिद्धिमपि प्राप्नुवन्ति। नाधिकृत्य विरक्ताणून् प्राहेदं साधनं हरः विरक्ताणून् शक्यते विषयीकर्तुं जगदखिलं शनैः। ये अणवः अविरक्ताः सन्ति तान् अधिकृत्य इदं हरः इदं साधनं न उक्तवान्। ये फले निर्विण्णा येषां ये चित्ताः न सन्ति, अर्थात निर्विण्णाः, अर्थात अतीव योगस्य एतान् अपेक्ष्य क्रियाम् अपेक्ष्य योगस्य योगपादस्य अतीव सूक्ष्मत्वात् तत्र अतीव उत्तमाधिकारी अर्थात निर्वाण दीक्षां प्राप्तस्य यद्वा के भवन्ति येषां कृते विरक्त अणूनाम् उद्दिश्य हरः भगवान् शिवः इदं साधनं प्रोक्तवान्, न तु पुत्रक दीक्षा इत्यादि वतां कृते इदं साधनं प्रोक्तम्। अथ उच्यते जन्मसहस्रसात्मीकृत विविध भोगाभ्यास विक्षिप्त चेतसाम् एते समाहितेन चित्तेन आत्मना शिवत्वाभ्युपगमात् इदानीं भविष्यति धारणाध्यानादिविधौ। किन्तु यत् सृष्टिकालम् आरभ्य एतावत्पर्यन्तं जीवः बहिर्मुखतया विषयेषु एव तावत् समर्पितः। तो जीवस्य चित्तं तो येषां चेतांसि जन्मसहस्र संस्कारवशात् एव और येषां चाञ्चल्यम् अतिशयते तेषां चेतसा संस्थितिः कथं स्यात्, न कथमपि सम्यक् निरुद्ध सकलवृत्तित्वेन अवस्थानं स्यात्। तत्र अवस्थानं तु भवति निरुद्ध सकलवृत्तित्वे वृत्तित्वेन। भगवता प्रोक्तं चञ्चलं हि मनः कृष्ण प्रमाथि बलवद्दृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। तो अत्र यद्यपि ये चञ्चलं मनः कृष्ण अत्र किमर्थम् उदाहरितं, चञ्चलं मनः कृष्णः तर्हि उदाहरितं यतोहि तस्य निसर्गतः एव विसर्गस्य चित्तस्य मनसः गति बहिर्मुखतया भवति। चञ्चलं हि मनः कृष्ण प्रमाथि बलवद्दृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। तथा अपि चण्डानिलोदुभूत तरङ्गस्य बाहुदे शक्यते प्रसरोद्धुं विषयेभ्यो न चेतसः। चण्ड अनिलोद्भूत तरङ्गस्य महोदधेः चण्ड अनिलोद्भूत महता तीव्रवेगेन जवेन तत्र झञ्झावातः झञ्झावाते यस्तरङ्गः भवति समुद्रस्य तस्य प्रसरः वरं कश्चित् रोद्धुं समर्थः स्यात्, किन्तु विषयेभ्यः चेतसः प्रवृत्तिः कोऽपि नाम अर्थ यः कश्चित् अपि रोद्धुं न शक्नोति नैतद्युक्तम्। यतो नेदं योगाख्यं साधनम् अविरक्तान् जन्तु नधिकृत्य परमेश्वर आदिदेश अपि तु प्रचुर वैराग्य निर्झर निर्धूत भवभोगस्प्रिया कलंकाः केऽपि एव सुचिरं संजात निस्तार संसार भोग भिजुगुप्सा पात्रमत्र इति। अस्मिन् यत् प्रोक्तं यत् भोग एतान् बहिर्मुखतया ये भोग विक्षिप्त
एतसां कृते एनं परमेश्वरेण न उपदिष्टं किन्तु प्रचुरवैराग्यं भवति प्रौढवैराग्यं तस्य निर्झरेण वैराग्यनिर्झरेण ये भवभोगः सांसारिकभोगानां येषां स्पृहा कलङ्कः निर्धूतः अर्थात् क्षालितः तो केऽपि एव सुचिरं सञ्जातनिस्तार संसार भोग विजुगुप्सा पात्रम् अत्र अधिकारी वर्तते यः कश्चित् तत्र केषाञ्चित् पराञ्चिखानि विदृणीत स्वयंभू अस्माद् परां कश्चिदान्तरात्मन् कश्चित् धीरः प्रत्यगात्मानमैक्षत् आवृत्य चक्षुर् अमृतत्वमित्यम् अत्र भवभोगस्पृहा कलङ्का केऽपि एव सुचिरं सञ्जात निस्तार संसार भोग विजुगुप्साः पात्रम् अत्र अधिक्रियते इति वाक्यशेषः न चाभ्यासवतां किमपि दुष्प्रापं दृष्टे विसम्भवति तेषां भवति योगे अभ्यासः अभ्यासवैराग्याभ्यां तन्निरोध भगवता यत् अर्जुनेन यत् पृष्टं तत् प्रश्नमात्रम् एव अत्र उपन्यस्तम् अस्य प्रत्युत्तरं भगवता किं दत्तम् अभ्यासेन तु कौन्तेय वैराग्येन तु गृह्यते तो शक्यते विषयीकर्तुं जगदप्यखिलं शनैः अभ्यासेन सम्पूर्णं जगदपि विषयीकर्तुं शक्यते किमुचित्रं वपुर्दान्तैः वैराग्याभ्यासशालिभिः ये दान्तात्मानः वैराग्यम् अभ्यासं वैराग्यं तत्र यहापि वैराग्यं दृष्टपदानुश्राविक विषयकार इव वैराग्यं भवति वै आगमिकेषु तत् तादृशेषु वैराग्येषु अभ्यास दृढभूमि इत्यादि अभ्यासवताम् इव येषां कृते भगवता योगमार्गः समाधेषां कृते एवं प्रोक्तं केवलं शिवतत्त्वं समाप्स्यसेत् और अन्यत् किमपि न कुर्यात् वैराग्येण नैष्क्रियेण अभ्यासेन च पुनः पुनः तदा सेवात्मकेन शालन्ते शोभन्ते इति शालन्ते शोभन्ते वैराग्यशालिनः अत्र शालिभिः ताच्छील्ये अर्थः न स्वीकृतं यद्वा आत्मनः बहुज्ञत्वज्ञापनाय शालिः तत् वैराग्यशालिः ताच्छील्यम् इति स्थाने शीलवैराग्यशालिभिः वैराग्यशालिन शालन्ते शोभन्ते इति वैराग्याभ्यासशालिनः दान्ताशोभशमयुक्ताः अत्र अधिकृता इति वाक्यशेषः एवं विधैर् योगिभिः शनैः शनैः निखिलमपि जगत् धारणाव्याप्तिक्रमेण गोचरीकर्तुं शक्यते किं पुनर्धेयं चित्रं पारमेश्वरं वपु अत्र लिख्यते ज्ञान योगसूत्रे वर्तते ज्ञानमानन्त्यम् यदानीं ज्ञेयस्वल्पे ज्ञानमानन्त तो ज्ञेयः यदानीं पंचभूतात्मके पंचभूते पंचतन्मात्रासु यद्वा तत्तद ज्ञानेन्द्रिय कर्मेन्द्रिय अंतःकरण इत्यादिषु एव यावत् ज्ञेयं पर्यवस्यति मन बुद्धि इत्यादिषु प्रकृति पुरुषमात्रे पर्यवस्यति यद्वा कंजुक पंचकं पंचके पर्यवस्यति एवं उत्तरोत्तर भूमिकासु यदानीं चैत्य तनुभूतं चैत्यं चिरातिरेकेण चैत्यं तनु भवति स्वल्पं भवति तदानीं भवति व्याप्तिक्रमेण तदानीं पारमेश्वरं वपुः स्फुरति ध्येयं किं पुनर्धेयं चित्रं पारमेश्वरं वपुः तो इहापि जगत् शनैः शनैः निखिलमपि जगत् धारणा व्याप्तिक्रमेण गोचरं कर्तुं शक्यते सम्पूर्णं भूरादिलोकानाम् अपि योगिनः एतत्र भवति वामे चक्षुषि संयमात् भुवनलोक ज्ञानम् संयमेन यदि वामे चक्षे गांधारी नाडी भवति गांधारी नाड्यां यदानीं योगः प्रविशति तदानीं तत्र संयमेन धारणा ध्यान इत्यादीनाम् एकत्र संयमेन भुवनलोक तत्र 14 भुवनानाम् और सप्तलोकानां यद्वा त्रिलोक्याभ्यन्तरे कुत्र किं भवति इति तस्य ज्ञानं योगिनः स्वयमेव स्फुरति किं पुनः ध्येयं चित्रं पारमेश्वरं वपुः यदि परमेश्वरस्य यद् ध्येयं यदि पारमेश्वरं वपुः स्यात् एवं लोकस्य जगतः ध्यानेन जगज्ञानं गोचरीकर्तुं
शक्यते तर्हि परमेश्वरध्यानेन परमेश्वरस्य वपुः अपि साक्षात्करोति इत्यत्र तु किमु वक्तव्यम्। एवं सालम्बनं योगम् उपदिश्य प्रकृष्टमनालम्बनमुपदेष्टं भूमिकां विरचयति एतावता सालम्बनं योगम्। एवं सालम्बनं योगम् उक्त्वा केयं वा रूपके यत्ता सर्वाधिष्ठान योगिनः सर्वदा सर्वभूतानां सर्वाकारोपकारिणः स्थान रूप प्रमाणानि परिकल्प्य स्वचेतसा यत्रोपरमते चित्तं तत्तद्धेयं पुनः पुनः। तो अस्य निरालंबने योगे तो नास्ति कापि बाधा। तत्रापि निरालंबे योगे अपि वैराग्य दान्तानाम् अर्थात येषाम् इन्द्रियाणां दमनं जातं तादृशानां ये ऐकामुष्मिके निर्विण्णाः अभ्यासे निरताः तेषां कृते एवं प्रोक्तम्। अन्येषां तेषां कृते सालम्बनं योगम्। इदानीम् अस्मादपि प्रकृष्टम् उत्कृष्टं निरालम् अनालम्बन योगम् उपदेष्टुम् आरभति। केयं वा रूपके यत्ता केयं वा रूपक यत्ता सर्वाधिष्ठान योगिनः सर्वदा यद्वा सर्वाधिष्ठान योगिनः परमेश्वरस्य इयमेव श्वेतादिवर्णा दशभुजा पंचवक्त्रादि आकृतिर्ध्यातव्या इति कोयम् एवं विधिम् एवं विधं रूपं प्रति नियमो न कश्चित् इति अर्थः। तत्र ये दीर्घता सालंबनं योगम् उपदिश्य प्रकृष्टमनालंबनम् उपदिष्टं भूमिकां केयं वा रूपक कायत्ता सर्वाधिष्ठान योगिनः सर्वदा सर्वभूतानां सर्वाधिष्ठान योगिनः परमेश्वरस्य इयमेव श्वेतादिवर्णा दशभुजा पंचाद्याकृति ध्येया ध्यातव्या इति कोयम् एवं विधं रूपं प्रति नियमो न कश्चित् इत्यर्थः। अत्र प्रश्नं निषेधार्थं प्रश्नं भवति काक्वा यत् केयं वा रूपक यत्ता सर्वाधिष्ठान योगिनः सर्वाधिष्ठानस्य योगिनः एयम् इत्येव ध्याये नित्यं महेशं रजगिरिनिभं चारुचन्द्रावतंसं यद्वा पञ्चवक्त्रं त्रिनेत्रम् इत्येव रूपम् इति रूपम् एव ध्येयम् इति नास्ति नियमः। सर्वदा अन्यथापि यस्य निदानशास्त्रे एवं वर्तते पंचमहाभूतानि पंचवक्त्रं तु नेत्रं पंचभूतानि सन्ति पृथिव्यप्तेज वायु आकाशः एकैकस्य इति प्रमात्र प्रमाण प्रमेय भेदेन विषमाक्ष इति प्रमात्र प्रमाण प्रमेय इति नेत्रत्रयं भवति। दश दिक्षु दश भुजाः भवन्ति। एवं परमेश्वरस्य स्थूलं रूपं यथा भगवते वर्तते सूक्ष्मे शनकैः धियं न्यसे स्थूलरूपं केवलं चित्तस्य स्थिरीकरणाय भवति। तदनन्तरं तस्य पारमार्थिके रूपे मनः निवेशयेत्। वैष्णवपक्षेपि एवमेव अपां तत्त्वं दरवरं किं तेजस्तत्त्वं सुदर्शनः अपां तत्त्वं दयि तत्र पंचमहाभूता स्वयं भगवान् आकाशात्मकः और पृथ्वी तेज वायु आकाश इति शंख चक्र गदा पद्म इति रूपेण विराजमान। यतो हि करे गृह्णाति अनेन एवमेव सूच्यते यत् भगवान् अन्तर्यामितया एषु प्रविष्टः। तो जगतीमपि व्याप्तुं सर्वाधिष्ठानस्य योगिनः सर्वदा सर्वभूतानां सर्वाकारोपकारिणः स्थानरूपप्रमाणानि परिकल्प्य स्वचेतसा तो एवं भगवतः सर्वरूपं सर्वं रूपं सर्वरूपं ज्ञप्तिरूपं ज्ञप्तिमात्रत्वं च परमेश्वरस्य परिकल्प्य स्वचेतसा अध्यारोपापवादरीत्या यस्मिन् यद् भवति तया रीत्या सर्वं परिकल्प्य सर्वदा सर्वभूतानां सर्वाकारोपकारिणः रूपप्रमाणानि परिकल्प्य स्वचेतसा यत्रोपरमते चित्तं तद्धेयं तत्तद्ध्येयं पुनः पुनः। तो तत्र पंचवक्त्रं त्रिनेत्रम् इत्यादि रूपं
अविधाय इति रूपं विहाय भगवतः पारमार्थिकं सर्वरूपत्वं सर्वात्मकत्वं सर्वरूपत्वं वितत वैभव विजृंभावतः परिमित रूपाकृति स्थानोपासनम असमीचीनम एव किल भगवतः। तो यत्र अ, ये एक परमेश्वर स्तवने भी वर्तते स्वच्छस्य पाद्यमर्घ्यं वा निराधारस्य चासनं शुद्धस्याचमनं कुतः। तो वितत वैभव विजृंभावता भगवतः वैभवः विजृंभति अति तस्य वैभवस्य विजृंभः भगवतः अतीव विस्तीर्णं। तो रूपाकृति स्थाने तो परिमितत्वं भवति। यदि पंचवक्त्रं त्रिनेत्रम् इति उक्ते सति केवलं पंच एव सर्वदा किमैकः महाभारते वर्तते। यस्मिन् सर्वं यतः सर्वं यः सर्वं सर्वदश्च यः यश्च सर्वमयं नित्यं तस्मै सर्वात्मने नमः। सर्वात्मने भगवति सर्वरूपस्य सर्वतोक्षिषु शिरोमुखः सर्वदा श्रुतिमल्लोके तत् पंच एव मुखाः त्रीणि एव चक्षुंषि और दश एव बाहु इति वक्तुं न समीचीनम्। किल भगवतः अतश्च बहिरन्तरवाची बहिरंतर वा अविचलित चेतसा। तो एवं भगवतः यत् पारमार्थिकं रूपं स्थान रूप प्रमाण आकृत्यादि परिकल्प्य स्थिरेण एकाग्रेण चेतसा भगवतः अंतःबहिरूपं परिकल्प्य यत्र भावशरीरे भूतशरीरे वा चित्तम् उपशाम्यति। भगवतः भूतशरीरे स्थूले पंचभूतात्मके वा और भावशरीरे मनसा यद् भगवतः सर्वव्यापकत्वं सर्वाधारत्वम् इत्यादि यद् भावितं तस्मिन् भावशरीरे यत्र चित्तस्य उपशमः भवति तत्र पुनः पुनः तत्रैव चित्तं समादधीत समाधातव्यः गुरूपदेश समधिगत युक्तिना ध्यातव्यम्। तो गुरूपदेश सम गुरूपदेशे गुरुणा किंबुदिष्टं युक्तयः दीयन्ते यथा कश्चित् विक्षिप्तचित्तः यद्वा तमसा अभिभूतस्य गुरु कथयति कि भोगो स्वजिह्वाग्रेण तालु तालु मूलं स्पृष्टतां भ्रूमध्ये ध्यानं क्रियते। भूमध्ये ध्यानं कुर्वन् और स्वजिह्वाग्रेण तालमूलं स्पृष्टताम्। तो गुरुना अनया युक्त्या यद्वा गुरोः मुखात् ये या काचन युक्तयः उपायाः ये केचन उपायाः विज्ञानभैरवादौ सन्ति तेऽपि गुरोर्मुखादेव एव प्राप्तव्या शोधव्या स्वयं तेषामभ्यासः न क्रियते। तो गुरूपदिष्ट उपदेश समधिगत युक्तीनां ध्यातव्यम्। स्पष्टं भवति नहीं भोविवत् जी महाराज। उक्तं च पारमेश्वरे तंत्रे नेन्द्रियाणि न प्राणा न मनोधिषणेषणा नाहमस्मिन् चान्योऽस्मि चित्तस्य प्रलयस्तथा चित्तक्षयपरावाप्तिरिति सत्यं गणाम्बिके इति सत्यं गणाम्बिके। तो कामिकागमे अत्र पारमेश्वरी तंत्रे इंद्रिय प्राण मन बुद्धि ऐषणा अर्थात इच्छा नाहमस्मि न चान्योस्मि चित्तस्य प्रलयस्ततः चित्तक्षय परावाप्ति इति सत्यं गणाम्बिके। जब चित्तक्षयः यत्र भवति चित्तक्षय एव विकल्पक्षय। ये आद्यन्त निभालन ये विकल्प क्षयः एव चित्तक्षय। चित्त विकल्पे क्षीणे विकल्पे न तो इंद्रियाणि भवन्ति न प्राणाः न मनः न बुद्धिः इच्छा और अहम त्वम इत्यादि विभागः यत्र न भवति तस्य नाम भवति चित्तप्रलयः। चित्तलयः तत्र तालुमूले कंठमूले वा संयमेन चित्तलयः भवति इति गुरूपदेश समधिगतयुक्तेन। यद्यपि योगशास्त्रे लिखितं चित्तमूले संयमात् तालमूले संयमात् चित्तक्षयः चित्तलयः। तो चित्तलय एव क्षयः चित्तस्य आत्मनि प्रलयः
अत्र चित्तप्रलय यत् उक्तं चित्तप्रलय एव चित्तक्षय तो तत् चित्तक्षय सचित्तक्षय एव परावाप्तिः पारमेश्वरी तन्त्रे प्रोक्तम् अतएव यत् चित्तं यत्र चित्तस्य उपशमः भवति तत्रैव मनः पुनः पुनः तत्र स्थापनीयम् अथ अस्यैव फलम् तेनास्य चेतसस्थैर्यं साविशेषगुणं शनैः उन्मील्य योगसंस्कारम् अथ विघ्नस्य जायते यस्य चित्ते तेनस्य चेतसस्थैर्यं यदि चित्तम् एकवारं स्वाधिष्ठाने प्रविलीयते ततः व्युत्थितः चित्तः स्थिरतरः भवति इदानीं सतु तस्य चित्तस्य इदानीं चित्तः बहिर्मुखतया बहिर्मुखः न भवति विषयान् प्रति न धावति सविशेषगुणं शनैः चित्तस्य स्थैर्यं प्राप्नोति तेन कथं प्राप्यते प्रलयेन लयेन सविशेषगुणं शनैः उन्मील्य योगसंस्थेन सविशेषगुणैः स्थैर्यं प्राप्नोति योगसंस्कारम् उन्मील्य यदानीं चित्तस्य प्रविलापनेन विघ्नानां नाशः भवति तदनन्तरं योगसंस्काराणाम् उन्मीलनं भवति योगसंस्कारे उन्मीलिते सति अत्र योगः इति योगसंस्कारः पुनः ऐक्ये अर्थे वर्तते युजिरयोगे इत्यनेन योगः योगसंस्कारः योगसंस्कारस्य उन्मीलनं भवति और तेन एवमातिष्ठतः सम्यग् विनैवाकारकल्पना तदनन्तरम् आकारकल्पना अकिञ्चित् चिन्तकस्य एव अग्रे यत् प्रोक्तं तत्र उपायान्तरे वर्तते अकिञ्चित् चिन्तकस्यैव गुरुणा प्रतिबोधितः उत्पद्यते आवेश साम्भव इति रीतः तत्र आस्था चेतसः कथम् इति यत् प्राक् पर्यनुयुक्तं तदर्थमिदं पर्यनुयुक्तं तत्र मुनिना प्रोक्तं निराकारस्य आकारादि रहितस्य निरूपस्य परमेश्वरस्य ध्याने चित्तस्य स्थैर्यं कथं स्यात् तस्य प्रत्युत्तरम् इदं प्रोक्तम् आदौ कस्य कृते एतावता यत् सगुणं साकारं ध्यान इत्यादिकं यस्य भोगेन यस्य चित्तं अभिक्षिप्तं तस्य कृते एवम् उक्तम् और यस्य यः विरक्तस्य समाहितकरणेन्द्रिय संचारवतां कृते निराधार येषां कृते निरालम्बनम् अनालम्बन उपदेश अनालम्ब योगस्य उपदेशः कृतम् विरक्तानां कृते तो अस्य फलं किं तो चित्त लयस्य फलम् एवं भवति यत् ततः व्युत्थितः चित्तः प्रविलीनः चित्तः पुनः व्युत्थितः स्थिरतरः भवति और विघ्नानां च निराकरणं भवति ततः प्रत्यक्षचेतनादिगमः और अंतरायाणाम् अभावश्च एवं सति अंतरायाणाम् अभावे सति योग संस्काराणाम् उन्मीलनं भवति प्रत्यक्षचेतनादिगमेन योग संस्काराणाम् उन्मीलनं भवति तेन अमुना प्रागुक्तेन योगिनस्य योगिनो निर्विघ्नस्य च सतः चेतसः स्थैर्यम् अचाञ्चल्यं परस्वरूप विश्रान्तेः इति विलक्षणं जायते कीदृशं तत्स्थैर्यम् इत्याह सविशेषगुणं सविशेषाः बहुधादिभिः मम तत्र मम ध्वनिः प्राप्नोति श्रोतुं शक्यते बहुधादिभिः एवं वाचा सम्यक् सविशेषगुणं सविशेषाः सातिशयाः गुणाः प्रागुक्ता अणिमादयो यत्र तत्तथा सविशेषाणां सातिशयगुणानां तत्र गुणः किन्तु किं कृत्वा एतत्तु उत्पद्यते इत्याह शनैर्योगसंस्कारम् उन्मील्य क्रमेण योगसंस्कारं तल्लयरूपं प्रकाश्य तद्वासनाधिष्ठितत्वात् तद्व्यवहारावस्थितस्य अस्य निर्विघ्नस्य सतः तत्रैव चित्तस्थैर्यं जायते
चित्तस्थैर्यं प्रागुक्ता अणिमादयो ఈ స్థైర్యం సవిశేష గుణం సవిశేషాः సాతిశయ గుణాः ప్రాగుక్తానిమాదయో యత్ర తత్తథ तद्भवति स्थैर्यं तत्र किमपि योगशास्त्रस्य योगात् ते समाधौ समाधौ व्युत्थाने उपसर्गाः अस्ति समाधौ उपसर्गा व्युत्थाने सिद्धयः इति इत्यस्मात् किञ्चित् अत्र भेदः वर्तते अणिमादीनामपि अत्र मन्ये सविशेषत्वं सविशेषाः अत्र प्राप्यन्ते चित्तविश्रान्ति यदानीं चित्तस्थैर्यपक्षे किं कृत्वा एतत्तु उत्पद्यते इत्याह शनैर्योगसंस्कारम् उन्मील्य क्रमेण योगसंस्कारं तल्लयरूपं प्रकाश्य तद्वासनाधिष्ठितत्वात् तद्व्यवहार अवस्थितस्य निर्विघ्नस्य सतः तत्रैव चित्तस्थैर्यं जायते तत्रैव यस्मिन् यत्र चित्तः प्रविलीनः पुरा तत्रैव स्थैर्यं जायते एवं मातिष्ठतः सम्यग् विनैवाकारकल्पना किञ्चित् चिन्तक तत्र स्थैर्यं कथं भवति तत्र आकारकल्पनायाः तत्र आवश्यकता नावशिष्यते आकार इत्यादीनां कल्पनां विनैव यत्र चित्तस्य स्थैर्यं भवति तेन आकारादिकल्पनां विना एव परमेश्वरस्य ये भवति प्रत्ययैकतानता तत्र ध्यातुः स्वरूपशून्यत्वम् अपि भवति ध्यातुः एव यदानीं शून्यत्वं भवति तत्र आकारकल्पनादीनां प्रसङ्गः नावशिष्यते अकिञ्चित् चिन्तकस्यास्य रूपम् उन्मीलति स्वयं स्वकं सर्वार्थदृक्क्रियारूपम् आनन्दं मयमव्ययम् अकिञ्चित् चिन्तक इदानीं चिन्ता कार्य तर्हि एव भवति इदानीं यावत् पर्यन्तं चित्तस्य लयः न भवति चित्ते स्थैर्यं न प्राप्यते तावदेव भवति रूपाकार इत्यादीनां कल्पना तावदेव भ्रमः भवति भ्रमप्रसक्तरूपाकार इत्यादिषु प्रवृत्तिर्भवति किन्तु यदानीम् अकिञ्चित् चिन्तकस्यास्य असौ योगी यदानीं शिव अत्र यस्य चिन्तकं नाम सङ्कल्पविकल्पानां यत्र अभावः भवति चित्तस्य लये सति रूपम् उन्मीलति स्वकं रूपम् उन्मीलति स्वकं रूपं तत्र नीलपीतादिवैचित्र्यं तु न भवति स्वकं रूपं तदा दृष्टुस्वरूपेव स्थानं यथा स्वरूपावस्थितिः योगशास्त्रे लिखितम् इहापि अस्य स्वरूपम् अस्य रूपम् उन्मीलति स्वकं रूपम् उन्मीलति अर्थात् स्वात्माभेदेन परमेश्वरम् अभ्युपगच्छति प्रत्यभिजानाति प्रत्यवमृशति सर्वार्थदृक्क्रियारूपम् आनन्दं मयमप्ययम् कीदृशम् अर्थदृक्क्रियारूप आनन्दरूप अव्ययरूपम् आनन्दमयम् अव्ययं स्वकं रूपम् उन्मीलति अस्य रूपस्य अस्य आत्मनः दर्शनेन किं भवति यत् प्राप्येन पुनर्दुःख योगम् इत्यवश्यवापहम् पुनः यस्य स्वस्वरूपम् अवाप्य पुनः दुःखं न भवति एतत् समस्तगुह्यानां गुह्यं सिद्धामरस्तुतं साक्षात् आलोचनं शम्भोः अत्युत्पावनमुत्तमम् योगस्य तत्र फलं भवति यं लब्ध्वा दुःखसंयोग वियोगं योगसंज्ञितम् यस्मिन् स्थित्वा न दुःखेन गुरुणापि विचाल्यते तं विद्यात् दुःखसंयोग वियोगं योगसंज्ञकम् एतावता अस्य योगस्य फलं चित्तस्थैर्यम् उत्तमाधिकारिणां कृते यत् प्राप्नोति तत्र ध्येयाकारता मापि स्यात् और ते साक्षात् स्वात्मा भेदेन परमेश्वरं स्वकं रूपम् अधिगन्तुं शक्नुवन्ति विवृष्टुं शक्नुवन्ति तत्कृते तैः एवम् अभ्यसनीयं चित्तलयः अभ्यसनीयम् ध्यानकोटिस्तमं लयः इति कस्मिंश्चित् आगमशास्त्रे लिखितम् एककोटिध्यानसदृशं चित्तलयः भवति यस्य चित्तः सकृदविप्रवीणः तेन पुनः तस्य वित्थानं यदानीं भवति तदानीं तस्य स्वभावतः एव तु स्वमहिमिनि एव स्थातुम् इच्छति विषयान् प्रति तस्य प्रवृत्तिः प्रारब्धभोगाय एव केवलं भवति यद्वा तत्र प्रवृत्तिः क्रियते
आचार्य जी बरोबर। तत्र अत्र सगुणरूपस्य चिन्तनस्य च तत्र किञ्चित् हेयत्वं न्यक्करणत्वं वा प्रतीयते, किन्तु सर्वरूपमयत्वात् यथा कृष्णात् परं किमपि तत्त्वम् अहं न जाने मधुसूदन, तथैव अत्रापि पञ्चवक्त्रं विष्णुम् इत्यादिरूपं शिवस्यैव सर्वरूपमयत्वात् तस्य हेयता कथं? अत्र हेयत्वं नास्ति। हेतुं यदि यस्य सूक्ष्मैक्षिकया अस्य ग्रन्थकर्तुः अभिप्रायः अयमेव प्रतीयते यत् अधिकारतारतम्यभेदेन अधिकारपरिपाकतारतम्येनैव यः साकारे चित्तं समाधातुं न शक्नोति, साकारे एव चित्तस्य समाधानं शक्यते। नीलपीतादिवैचित्र्यं क्रिया गुणविशेष आकृतिः और किं भवति विशेष आकृति संबंध समवाय इत्यादीन आश्रित्य एव चित्ते काचित् कल्पना स्फुरति, किन्तु यत्र एवं न भवति, परमेश्वरे एवं न भवति, तो तत्र यत् उच्यते मंदमध्यानाम् उपकाराय भगवतः परमेश्वरेण सगुणसाकारादिरूपं प्रस्तुतं, किन्तु तत्र तावदैकपरिमितः न स्यात् इति। कुतो न आचार्य तत्रापि यदि शक्ति एव कृष्णात् परं किमपि तत्त्वम् अहं न जाने। तो अत्र हेतुः किम् उच्यते भगवान् ये मधुसूदन स्वामी हेतुः अस्य किं भवति वंशी विभूषितकरात् वंशी विभूषितकरात् नवनीरदाभात् वंशी भवति वंशी तत्प्रेम रूपिका वंशी तत्प्रेम रूपिका यत्किमपि चित् शक्त्यात्मिका वंशी भवति, तो सा करे अस्य अर्थात अंतर्यामितया वृत्तीनां नियामकत्वात् एव कृष्णात् परं तत्त्वमहं न जाने। नो चेत् वंशी इति यस्य कस्यापि गोपालकस्य हस्ते वंशी भवति तेनैव तस्य परमतत्त्वरूपत्वं तु न भवति। वंशी विभूषितकरात् अत्र पञ्चमी कस्मिन् अर्थे वर्तते नवनीरदाभात् नीरदे तत्र नीलपीतादिवैचित्र्याणां तस्मिन् गभीने नीलवर्णे समावेशः जाये। पीताम्बरा पीताम्बरः किं सर्वात्मने पीताम्बराय तत्र निदानशास्त्रं नाम भवति यद् भगवतः शङ्खचर्गदा पद्म वीणा ये किं वेणु इत्यादि रूपं मयूरपिच्छ इत्यादीनां निदानं भवति। तत् सर्वादौ भगवतः वंशी विभूषितकरात् तत्र वंशी भवति शब्दब्रह्मणः। शब्दब्रह्म यस्य हस्ते अर्थात शब्दब्रह्मणि निष्णातः परब्रह्मादिगच्छति स एव परब्रह्मरूपः भगवान् कृष्णः परमतत्त्वः वंशीम् अर्थात वंशी रवेण शब्दब्रह्मात्मक शब्दब्रह्म विषेण सौहृदानां हृदये चैतन्यं सञ्चारयति, तेन कृष्णतत्त्वस्य बोधः भवति इत्येव वंशी विभूषितकरा अस्मात् कारणात्। वंशी विभूषितकरा नवनीरदाभात् पीताम्बरात् पीताम्बरं सर्वेभ्यः यः कश्चिदपि धर्तुं शक्यते तेनैव तस्य परमतत्त्वं तु न भवति। हेतुः वदति तत्र स्वामी मधुसूदन स्वामी चरणः यत् पीताम्बरः किं पीताम्बरः भवति सर्वात्मकत्वं सर्वात्मने पीतवस्त्राय नमः एवं अस्मत् पूजा उपचारादौ येषां पारमार्थिकं रहस्यम् अपि मनसि निधाय पूजा क्रियते। तो पीताम्बरात् अरुणबिम्बफलाधरोष्ठात् अरुणबिम्बफलमुखं भवति मुखं तत्र वागात्मकत्वम् अग्निर्वाग् भूत्वा मुखं प्राविशत् तत्र भगवतः सर्ववाङ्मयत्वात् पीताम्बरात् अरुणबिम्बफलाधरोष्ठात् पीताम्बरात् अरुणबिम्बफलाधरोष्ठ पूर्णेन्दुसुन्दरमुखा निरतिशय प्रेमास्पदत्वात् आत्मव्यतिरिक्ते परमप्रेमास्पदत्वं यस्य भवति स तु प्रियं त्वां रोत्स्यति इति रीत्या नूनं दुःखं निपतिष्यति। परमप्रेमास्पदत्वात् परमात्मनः भगवतः कृष्णस्य एव निर्दशीयानन्दरूपत्वं विशिंशितुं भगवतः एवं विधं रूपम् एकः हेतुत्वात्
तस्मात् हेतुना कृष्णात् परं किमपि तत्त्वम् अहं न जाने। तर्हि तदतिरिक्तं किमपि तत्त्वं नास्त्येव तर्हि निषेधस्य आवश्यकता नास्ति यदि नहीं नहीं, तत्त्वातीतः कथं भवेत्? भगवतः अपि ज्ञातं यत् सन्ति चतुर्विंशति साङ्ख्यादिमते चतुर्विंशति तत्त्वानि सन्ति, नैयायिकानां मतेऽपि सन्ति भूतपदार्थाः, किन्तु एभ्यः अधीत्य एव भगवतः प्रपञ्चानवच्छिन्नस्य परमस्य भगवतः कृष्णचन्द्रस्य लाभः नाम तत्र लाभः अपि स्वात्माभेदेति। एतषे आनन्दरूपत्वात् पूर्णेन्दुसुन्दरमुखात् अरवेन्द्रनेत्रात् कृष्णात् परं किमपि तत्त्वम्। पूर्णेन्दु सुंदर मुखाद इत्यादि कल्पना आवश्यकता तो नास्ति आचार्य किन्तु उच्च तर्हि तत्र कल्पना नास्ति, किन्तु तत्र हेतुः कृष्णात् परमत्वे हेतुः भवति भगवतः कृष्णस्य परमप्रेमास्पदत्वम्। सगुणरूपतया सगुणरूपतया अपि सगुणरूपं धृत्वापि भगवान् स्वभक्तान् बुन्दमध्यान्नपि आदौ स्वसगुणे रूपे भगवतान् प्ररोच्य तदनन्तरं स्वकीये पारमार्थिके रूपे नो चेत् भगवान् नक्कीद सिद्धीकरदा केवलं वीक्षा एव हेतुभ्यः भगवतः कृष्णात् परमत्वं तावत्तु व्यक्त्यर्थं भावितं द्वैतं अद्वैतादपि नादपि कल्पितम्। आपाततः महताम् आशयः अपि तदेव भवति, केवलं भावनामात्रम् एव तन्नास्ति। अस्य एवंविधं भगवतं श्रीकृष्णं सर्वभूतान्तरात्मानं यदि परमप्रेमास्पदत्वेन कश्चित् जानाति तेन सर्वं ज्ञातम्, अस्मात् परं किमपि ज्ञातव्यं नास्ति इति भगवतः मधुसूदनस्वामिचरणानाम् अभिप्रायः। यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते इत्यपि भगवतैव उक्तमस्ति अव्यक्तान् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते और ये तो अनन्यैव योगेन मां ध्यायन्तु उपासते तेषां अस्य पूर्वश्लोक पूर्वार्धः किं वर्तते? अव्यक्ता हि गतिर्दुःखं देहवद्भिः। तत्र देहवद्भिः इत्यस्य अर्थः देहाभिमानिभिः इति कृतः। सत्यं यथा यावत् देहाभिमानं तावत् परमेश्वरः अपि कश्चित् सगायः सगुणः साकारः भविष्यति। यथा अहं जैत्रः मैत्रः कृषकगौरवः शुक्रांशुः खर्वः वा तथैव ईश्वरः अपि मादृशः कश्चित् भविष्यति इति भ्रमः भवति सर्वेषाम्। तर्हि महारासापि कल्पना विभ्रमैव आचार्य महारासः सुखेन यदुक्तं तादृशं पञ्चाध्याय्यं पञ्चरासपञ्चाध्याय्यं यदुक्तं कल्पना तु किं वा नहीं तत्र किं वर्तते भवता किं मया सम्यक् श्रुतं पुनः उच्यताम्। तत्र रासपञ्चाध्याय्यां भगवता श्रीकृष्णस्य महारासस्य परिकल्पना उपस्थाप्यते। ये पठनीयं भवता श्रीधर्यां भगवन् श्रीधराचार्यः लिखति एवं शृङ्गाररसप्राधान्येन ब्रह्मतत्त्वं मया प्रतिपाद्यते इति मया प्रतिज्ञा वर्तते। सत्यं सत्यं शृङ्गाररसप्राधान्येन ब्रह्मतत्त्वं कथं प्रतिपाद्यते? ब्रह्मतत्त्वे सर्वाधिकं प्रतीकत्वं भवति शृङ्गारस्य। सत्यं शृङ्गार तत्र उक्तं महतामपि चेतांसि जो केनापि निरोद्धुं न शक्यते। स्वयं शिवः अपि तत्र ये केनापि अस्य शृङ्गारे इति रसस्य अतीव बहु वेगः भवति। ब्रह्मे सत्यविवेकः भवति, सत्यविवेकः भवति। शृङ्गारस्य प्राधान्येन ब्रह्मतत्त्वस्य प्रति पिपित्सया श्रीधराचार्यः रासपञ्चाध्याय्याः तत्र अस्योपरि भाष्यं कृतवान्। भाष्यं वा टीका वा, किन्तु तत्रापि अद्वैते पर्यवसानम्। यथार्भकस्वप्रतिबिम्बमित्रमः रेमे रमेशो ब्रजसुन्दरीणां यथार्भकस्वप्रतिबिम्ब तत्र अद्वैतः भगवान् एव स्वयं अस्मिन् रासे पुरा किं वीक्षरन्तो पुंश्चक्रे। ये रासपन्थ्याध्याये इत्यादीनाम् अध्ययनम् अपि गुरुपरम्परया एव भवति। भगवान् यदि स्वयं कश्चित् पुस्तकं कृत्वा पठेत् चेत् तेन अस्य पारमार्थिकं रहस्यं न आयाति। सत्यं यद्यपि भगवान् भक्तिम् इच्छति परमेश्वरस्य अभिमानतिं द्वेषित्वात् दैन्यक्रियत्व यत्त्वा प्रियत्वाच्च भगवान् कीदृशः इति अहं न जानामि इति उक्ते सति भगवान् अतीव प्रसीदति।
एवं किन्तु एभ्यः ग्रन्थकर्तृभ्यः येषाम् अभिप्रायः निगूढोऽभिप्रायः सम्प्रदायविद्भिरेव ज्ञातुं शक्यते। तत्र एकेन हरिसूरि इत्यस्य उत्प्रेक्षा वर्तते। तस्य उत्प्रेक्षायां अनेन पश्यतु पणशी किं वर्तते वैजापुर नरहरि वैजापुर शास्त्री इत्यनेन टिप्पणम् अपि लिखितं टीका अपि वर्तते। तस्मिन् अशेषरासपञ्चात्मयाः महावाक्यार्थी तात्पर्यः वर्तते। सत्यं यतोहि निवृत्तिनिकुञ्जः निकुञ्जः निकुञ्जः कुञ्जः निकुञ्जः निवृत्तिनिकुञ्जः कुञ्जः भवति जागृतावस्था निकुञ्जः भवति स्वप्नावस्था निवृत्तिनिकुञ्जः भवति सुषुप्त्यावस्था सुषुप्त्यावस्थायाः परतरा तुरीयः स्वयं भगवान् श्रीकृष्णः स भक्तान् तत्र नेतुं वृत्तिविसर्जनं वृत्तिः अपि वृत्तिज्ञानम् अपि न भवति तुरीयावस्थायां वृत्तेः अन्तःकरणावच्छिन्नत्वात् बोधस्य यद् अहङ्कारावच्छिन्नत्वमपि किं न स्यात् सुखोऽहं किलविलाप त्वमहं अस्वाप्सं किञ्चिदवेदिशम् इत्यादिवत् तत्र या वृत्तिः वर्तते ब्रह्माकारा वृत्तिः सा भवति अनयारादितो न्यूनं भगवान् हरिरीश्वरः सत्यं तुरीयात्तुरी इदानीं भगवान् प्रलुप्तः तदानीं गोपी इत्यादीनाम् अहमेव परमप्रेमास्पदः मद्व्यतिरिक्तं मन्यद् भवता भवत्या त्वदीभिः भवतीभिः अन्यत् किमपि क्वचिदपि परमप्रेमास्पदः न निधातस्य नो चेत् बहु दुःखं प्राप्स्यः एवं बोध्य गोपीजनान् प्रबोध्य भगवान् तुरीयावस्था तुरीय रूपः भगवान् स्वयम् अन्तर्दधे तदानीं भक्त्यातिशयितया तत्र आविर्भूतः पुनः ततः निर्गतः विकुञ्जे प्रविलीनः विकुञ्जकारणावस्था भवति कारणावस्था विवाहपरतरः किमपि इदन्तारास्पदत्वेन किमपि अधिगन्तुं किमपि प्राप्तुम् अधिगन्तुं वा न शक्यते तत्र स्वात्माभेदेन एकां वृत्तिम् अवलम्ब्य सा भवति एका गोपी सा एक सर्वापि गोप्यः उपनिषत्सुन्दर्याः सन्ति अवान्तरवाक्यरूपिण्याः प्रमाथवाक्य योगिनां पक्षे गोप्यः भवन्ति नाडी नाडीजनवयस् ये अतीव ये केवलं साधारणां मनोविनोदाय एव ये अङ्गनी माधव इत्यादि आसपञ्चाध्यायावपि अपातः एवमेव भगवतः नन्दमत्याधिकारीन् वीक्षयेव पञ्चवक्त्रं पवित्रम् इत्यादि ध्यानं सत्यं तो यावत् विवेकवैराग्यपरिपाकः स्वात्माभेदेन अप्रतिबन्धुं यावत् तेषां योग्यता उत्पतस्यत् तावतैः किं करणीयम् इति किमपि न करणीयम् इति प्रसङ्गः मा भवति तैव भगवतः इयं रूपं विकल्पितम् अनेन रूपेण मां ध्यायताम् तं ध्यायमान मयूरपाठे की द्विप्रकाररूपा वर्तते एकस्तु वर्तते प्रत्यप्ते सविदमोधाया मरुतः निलिष्यतरोमाणः प्रमदसलिलोधसंगतदशः यदा अग्रे किं वर्तते वो भवीय यदालोक्याह्लादं हृदैर्मे यदालोक्यालौकादे हृदयैव निमज्ज्यामृतये ददति अन्तस्तत्पुङ्किमपि अविनः सुदिलभवा तस्य रूपस्य अतीव उत्तमाधिकारिणां विषये ये हि निर्धूत येषां वैराग्य निर्वेदधारायां तेषां सम्पूर्णं कलुषः यत् भोगासक्तिकलुषः यैः प्रक्षालितं तेषां कृते ईदृशं रूपं तत्र निर्विण्णानाम् ये अभ्यासवैराग्याभ्यां तन्निरोधः यत् उक्तं तत्र अभ्यासो हि नाम अनधिगत आत्मरूपवदामभ्यासः भवति और ये वैराग्यं मध्ये अन्यत्र स्मार्त् ये निर्विण्णाः आत्मव्यतिरिक्तात्मा ये अन्यत्र विषयेन्द्रिय निकर्षजन्य भोगेषु एव तावत् पर्यवसिताः तैः तेषां तैः आत्मदत्तस्य तेषां जिज्ञासाम् आरभ्य साक्षात्कारपर्यन्तं क्वचिदपि तेषां रूपे वृत्तिः न भवति तो भवतां मते
ये सर्वेषां कृते प्रतीयुषोगुणं कृष्णात् परं किमपि तत्त्वमहं न जाने एव परमतत्त्वं किं तत्र हेतुः किं ततो नैयायिकेषु अन्यथा एवं श्रूयते यत् ये पुरानैयायिकाः आसन् मधुसूदन सरस्वती स्वामिनः पुरानैयायिकाः आसन् सत्यं सत्यमेतत् काश्यां केनचित् प्रेतेन कृष्णमन्दिरे दीक्षिताः तेन ते अतीव कृष्णासक्त मनसा वृन्दावनं वाजताः ते तत्र हेतुः हेतुः किं वर्तते वंशे विभूषितकरात् तत्र भगवतः कृष्णात् परमतत्त्वे परमतत्त्वे वंशी ऊर्जितकरत्वं तु हेतुः नास्ति नवनीरदाभात् मेघगम्भीरश्यामवर्णस्तत्र हेतुः नास्ति पीताम्बरात् पीताम्बरवेष्टितगात्रत्वमपि तत्र हेतुः नास्ति अरुणबिम्बफलाधरोष्टात् सुन्दरमुखाकृतिः प्रीत्युतफुल्लविलोचनाः और मधुरम् अधरम् अधरयुगलम् अपि तत्र हेतुः नास्ति तत्र एतेषां निदानरीत्या तेषां किं रहस्यं यथा पार्वती वंशीतप्रेमरूप्या आत्मनि यः निरतिशय प्रेमास्पदत्वं यः आत्मनि इच्छति आत्मव्यतिरिक्ते क्वचिदपि यस्य परमप्रेमास्पदत्व उत्कीर्ण जन्यते तस्य कृते परमतत्त्वं भगवान् श्रीकृष्ण एव येषां हेतूनां बहुधा चिन्तनं क्रियते सुखस्य तो गुरुजी सुखस्य तो स्वाभाविकी तत्र संस्थितिरासीत् किन्तु वराह पीडन नटवरकर्णयो कर्णिकारं विवृद्वासा कनककौशं वैजयन्तीं च मालां वन्द्रान् वेणोरधु यावीते त्रावि ये भवस्यसेगा विद्वद्वीयस्य यो पारमार्थिको अर्पितम् एवं तत्र आख्यायिका अपि वर्तते भगवान् शुकः स्वपितुः साक्षात् श्रीमद्भागवतं न विरक्तः सन् वने स्थित्वा निदिध्यासनं कुर्वन् आसीत् तदानीं तस्य व्यासस्य भगवतः केचन शिष्याः एवम् एनं श्लोकं जेगीयमानाः तत्र सम्प्राप्ताः तो सहसा तस्य भगवतः सगुणसाकार्ये मतिरुत्पन्ना यतोहि तत्र निश्चितं यत् भावी आसीत् यतेषां द्वारेणैव जनस्य उद्धारः भविष्यति और येषां द्वारेण तदैव आदौ निर्गुणे आसक्तिं विहाय अगुणे आसक्तिं जनयितुं भगवतः व्यासेन तत्सर्वं प्रपञ्चितं तत्र वरः पीडं नटवरवपुः धरणीयो करिकारम् इत्यापि प्रीहिवृत्तौ इत्यनेन वरः पीडम् अर्थात् ब्रह्म आपीडं तत्र ब्रह्म एव अन्तःकरणाः असंभिन्नाः सन् प्रपञ्चावच्छिन्नाः सन् ये आकारदां प्राप्तः एवमस्य पारमार्थिकः अर्थः अपि तत्र तत्र वेददर्शनादिशास्त्रेषु कृतभूरिपरिश्रमः एव सम्यक् ज्ञापयितुं शक्नुवन्ति नो चेत् केवलं श्लोकपाठमात्रेण यत् मनसि कल्पना स्फुरति तस्य तावदेव भगवतः रूपं भवति इति निश्चयः न शक्यः निश्चेतुं न शक्यः चरणकमलये प्रतितते समर्पयामि आनन्दित अद्य कालश्लो जातः ओम नमो हप्तरार्थाय लोकानां स्थितिः भवि सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पुण्यकृत्यगिधायिने चिदानन्दघनस्वात्मा परमार्थावभास नारायण आचार्य प्रणम्यन्ते स्वामी